या देवी सर्वे भूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमः नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमः नमः। या देवी सर्वभूतेषु वित्तं देहि संस्थिता नमस्तस्यै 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 नमः नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमः नमः। या देवी मातृभूते संस्थिता नमस्तस्यै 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 नमः नमः। या देवी सर्वभूतेषु विद्यां देहि संस्थिता नमस्तस्यै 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 नमः नमः।